हरि शरणं राधेश्याम राधेश्याम श्याम श्याम राधे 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 कृष्ण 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 राधे राधे राधेश्याम श्याम श्याम राधे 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 कृष्ण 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 राधे राधे। ओम श्रीमद्भागवत महापुराण चतुर्थ स्कंद अथ द्वाविंशोऽध्याय मैत्रेय उवाच जनेषु प्रगृणत्स्वयं पृथुं पृथुलविक्रमं तत्रोप जग्मुर्मुनयस्तत्वारः सूर्यवर्चसः तांस्तु सिद्धेश्वरान् राजाभ्युम्नोः वतरतोऽर्चिषा लोकान् पापान् कुर्वत्या सानुगोचश्च लक्षितान् तदर्शनोद्गतान् प्राणान् प्रत्यादित सूर्यवोथितः स सदस्यानुगो वैन्य इन्द्रियेष्व गुणानिव गौरवाद्यन्त्रितः सभ्यः प्रश्रयानत कन्धरः विधिवत् पूजयाञ्चक्रे गृहीताघ्यरहणासनान् तत्पादशौचसलिलैर्मार्जितालकबन्धनः तत्र शीलवतामृतमाचरन्मानयन्निव हाटकासन आसीनान् स्वधिष्णेष्विव पावकान् श्रद्धासंयमसंयुक्तः प्रीतः प्राह भवाग्रजान् पृथुरुवाच अहो आचरितं किं मे मङ्गलं मङ्गलायनः यस्य वो दर्शनं ह्यासीत् दुर्दर्शानां च योगिभिः किं तस्य दुर्लभतरमिह लोके परत्र च यस्य विप्रः प्रसीदन्ति शिवो विष्णुस्तसानुवः नैव लक्षयते लोको लोकान् पर्यटतोः पियान् यया सर्वदृशं सर्व आत्मानं येष हेतवः अधना अपि ते धन्यः साधवो गृहमेधिनः यद्गृहाह्यर्यम्बु तृणभूमीश्वरावराः व्यालालयद्रुमा वैते त्यरिक्ताखिलसम्पदः यद्गृहास्तीर्थपादीय पादतीर्थविवर्जितः स्वागतं वो द्विजश्रेष्ठा यद्व्रतानि मुमुक्षवः चरन्ति सदया धीरा बाला एव बृहन्ति च कच्चिन्नः कुशलं नाथा इन्द्रियार्थात् भवेदिनां व्यसना वाप एतस्मिन् पतितानां स्वकर्मभिः भवत्सु कुशल प्रश्न आत्मारामे सुनेष्यते कुशला कुशला यत्र न सन्ति मतिवृत्तयः तदहं कृतविश्रम्भः सुहृदो वस्तपशूनां सम्पृच्छे भव एतस्मिन् क्षेमः केनाञ्जसा भवेत् व्यक्तमात्मवतामात्मा भगवानात्मभावनः स्वानामनुग्रहा इमां सिद्धरूपी चरत्यजः मैत्रेय उवाच पृथोस्तत्सूक्तमा कर्ण्य सारं सुष्ठुमितं मधु स्मयमान इव प्रीत्या कुमारः प्रतिवाच सनत्कुमार उवाच साधुपृष्ठं महाराज सर्वभूतहितात्मना भवता विदुषा चापि साधूनां मतिरीदृशे सङ्गमः खलु साधूना उभयेषां च सम्मतः यत्सम्भाषणसं प्रश्नः सर्वेषां वितनोति सम् अस्त्येव राजन् भवतु मधुद्विषः पानारविन्दस्य गुणानुवादने रतिर्दुरापा विधुनोति न इष्ठिगे काङ्कषायं मलमन्तरात्मनः शास्त्रेषु यानेव सुनिश्चितो नृणां क्षेमस्य सध्यग् विमृशेषु हेतुः असङ्ग आत्मव्यतिरिक्त आत्मनि दृढारतिर्ब्रह्मणि निर्गुणेच्छया शास्त्रधया भगवद्धर्मचर्यया जिज्ञासया आध्यात्मिकयोगनिष्ठया योगेश्वरोपासनया च नित्यं पुण्यश्रवः कथया पुण्यया च अर्थेन्द्रिया राम सगोष्ठ्यतृष्णया तत्सम्मता नाम परिग्रहेण च विविक्तरुच्या परितोष आत्मन् विना हरेर्गुणपि योषपानात् अहिंसया पारमहंसचरयया स्मृत्या मुकुन्दा चरिताग्रेसीधुना मय्यमैरकामैर्नियमैश्चाप्य निन्दया निरीहया द्वन्द्वतितीक्षया च हरेर्मुहुस्तत्परकर्णपूर्वगुणाभिधानेन विजृम्भमाणया भक्त्या ह्यसङ्गः सत्सत्यनात्मने स्यान्निर्गुणे ब्रह्मणि चान्दसारतिः यदा रतिर्ब्रह्मणि नैष्ठिकी पुमा नाचार्यवान् ज्ञानविरागरं हसा दहत्यवीर्यं हृदयं जीवकोशं पञ्चात्मकं योनिमिबोधितोऽग्निः दग्धाशयो मुक्तसमस्ततद्गुणो नैवात्मनो बहिरन्तर्विचष्टे परात्मनोर्यद्व्यवधानं पुरस्तात् स्वप्ने यथा पुरुषस्तद्विनाशे आत्मानमिन्द्रियार्थं च परं यद्भयोरपि सत्याशय उपाधौ वै पुमान् पश्यति मान् नान्यदा निमित्ते सति सर्वत्र जलदा जलादावपि पुरुषः आत्मनश्च परस्यापि भिदां पश्यति नान्यदा इन्द्रियैर्विषयाकृष्टे
राक्षिप्तम क्षिप्तम ध्यायताम मनः चेतनाम हरते बुद्धे स्तंभस्तो यमिव हृदात् भ्रस्यत्यनु स्मृति स्थित ज्ञान भ्रंश स्मृति क्षय तद्रोधम कवयः पराहु रात्मा पन्नव गमात्मनः नाथ परतरो लोके पुंसः स्वार्थ व्यतिक्रमः यद ध्यान्यस्य प्रेयस्तो मात्मनः स्वव्यतिक्रमात् अर्थेन्द्रियार्थाभिध्यानं सर्वार्था पन्नवो नृणां भ्रंशितो ज्ञान विज्ञान देनाभिशति मुख्यतां न कुर्यात् कर्चित् संगं तमस्ति भ्रमति तीरिशोः धर्मार्थ काममोक्षाणां यदत्यन्त विघातकं तत्रापि मोक्ष एवार्थ आत्यन्तिकत एष्यते त्रैवर्ग्योऽर्थो यतो नित्यं कृतान्त भयसंयुतः परे वरे च ये भावा गुणव्यतिकरादनु न तेषां विदिते क्षेम मीश विद्वंसिताशिषां तत्त्वं नरेन्द्र जगतामथता सुषां च देहेन्द्रियाशुधिषणात्मभिराभृतानां यः क्षेत्रवित्तपतया हृदि विश्वगाभिः प्रत्यक्षकास्ति भगवांस्तम वेहि सोऽस्मि यस्मिन्निदं सदसदात्मतया विभाति माया विवेक विद्युति सृजि बाहि बुद्धि तं नित्यमुक्त परिशुद्ध विबुद्ध तत्त्वं प्रत्यूढकर्मकलिल प्रकृतिं प्रपदे यत्पादपङ्कजपलाशविलासभक्त्या भक्त्या कर्माशयं प्रथितमुद् ग्रथयन्ति सन्तः तद्वन्त रिक्तमतयो यतयो विरुद्ध श्रोतो गणास्तमरणं भज वासुदेवं कृशो महानिह भवार्णवम प्लवेशां षड्वर्गनक्रम सुखेन नित्ति रसन्ति तत्त्वं हरिर्भगवतो भजनीयमग्रिं कृत्वडुपं व्यसनमुत्तर दुस्तरारणं मैत्रेय उवाच य एवं ब्रह्मपुत्रेण कुमारेणात्ममेधसा दर्शितात्मगतिः सम्यक् प्रशस्योवाच तं नृप राजोवाच कृतो मेऽनुग्रहः पूर्वं हरिणार्थानुकम्पिना तमापादयितुं ब्रह्मन् भगवन् यूयमागतः निष्पादितश्च काष्ठेन भगवद्भिर्घृणालुभिः साधुच्छिष्टं हि मे सर्वमात्मना सह किं ददे प्राणादाराः सुता ब्रह्मन् गृहाश्च सपरिसरः राज्यं बलं महि कोश इति सर्वं निवेदितं सैनापत्यं च राज्यं च दण्डनेतृत्वमेव च सर्वलोकाधिपत्यं च वेदशास्त्रविदर्हति स्वमेव ब्राह्मणो भुङ्क्ते स्वं वस्ते स्वं ददाति च तस्यैवानुग्रहेणान्नं भुञ्जते क्षत्रियादयः यैरीदृशी भगवतो गतिरात्मवादे एकान्ततो निगमिभिः प्रतिपादितानः तुष्यन्त्वदभ्रकरुणः स्वकृतेन नित्यं को नाम तत्प्रति करोति विनोदपात्रं मैत्रेय उवाच त आत्मयोगपतय आदिराजेन पूजितः शीलं तदीयं संसन्तः खे भुवन् मिषतां नृणां वैन्यस्तु धुर्यो महतां संस्थित्या अध्यात्मशिक्षया आप्तकाममिवात्मानं मेन आत्मन्यवस्थितः कर्माणि च यथा कालं यथा देशं यथा बलं यथोचितं यथा वित्तमकरोत् ब्रह्ममा सात्कृतं फलं ब्रह्मणि विन्यस्य निर्विसङ्गः समाहितः कर्माध्यक्षं च मन्मान आत्मानं प्रकृतेः परं गृहेषु वर्तमानोऽपि स्वसाम्राज्य श्रियान्वितः नाशजतेन्द्रियार्थेषु निरहम्मतिरकवत् एवम् अध्यात्मयोगेन कर्माणि अनुसमाचरन् पुत्रानुत्पादयामास पाञ्चार स्यात्मसम्मतान् विजितासं धूम्रकेशं हर्यशं द्रविडं भृगं सर्वेषां लोकपालानां दधारैकः पृथुर्गुणान् गोपिथाय जगत्सृष्टे कालेष्वेष्वेच्युतात्मकः मनोवाग्वृत्तिभिः सौम्यैर्गुणैः संरञ्जयन् प्रजाः राजेत्यधान्नामधेयं सोमराज इवापरः सूर्यवद्विसृजन् गृणन् प्रतपंस भुवो वशो दुर्धर्षस्तेजसे वाग्निर्महेन्द्र इव दुर्जयः तिथिक्षया धरित्रीव द्यौरीवाभीष्टदो नृणां वर्षति स्म यथा कामं पर्जन्य इव तर्पयन् समुद्र इव दुर्बोधः सत्त्वेनाचलराडिव धर्मराडिव शिक्षाया मासरे हिमबानिव कुबेर इव कोषाढ्यो गुप्ताथो वरुणो यथा मातरिष्वेव सर्वात्मा बलेन सह सौजसा अविसह्यतया देवो भगवान् भूतराडिव गन्धर्व इव सौन्दर्ये मनसी मृगराडिव वात्सल्ये मनुपन् नृणां प्रभुत्वे भगवान् यः बृहस्पतिर्ब्रह्मवादे आत्मवत्त्वे स्वयं हरिः भक्त्या गोगुरुविप्रेषु विश्वक्षेनाभिवरतिषु धिया प्रसवशीलाभ्या मातृतुल्यः परोद्यमे कीर्त्योद्भवगीतया पुम्बे स्त्रैलोक्ये तत्र तत्र प्रविष्टः कर्णरन्ध्रेषु स्त्रीणां रामः सतामिव
यदि श्रीमद्भागवत महाप्राणी पारमहंस संहिता चतुष्कंधे पृथ्वी द्वादश श्री हरे नमः श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव जिहे पिबस्वामृतमेत देव गोविंद दामोदर माधवेदी गोविंद गोविंद हरे मुरारे गोविंद गोविंद मुकुंद कृष्ण गोविंद गोविंद रथांग पाणी गोविंद दामोदर माधवेदी गोविंद दामोदर माधवेदी गोविंद दामोदर माधवेदी य प्राकृतैर्ज्ञान पथैर्जनानां यथाशयं देहगतो विभाति यथा निल पार्थिवमाश्रितो गुणं स ईश्वरो मे कुरुतां मनोरथम् ओम श्रीमद्भगवद्गीता ओम श्री परमात्मने नमः अथ तृतीयोऽध्यायः अर्जुन उवाच ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रणेव वाक्येन बुद्धिं मोहयसि भवे तदेकं पदं निश्चित्य येन श्रेयोऽहमाप्नुयां श्रीभगवान् उवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगे न साङ्ख्यानां कर्मयोगे न योगिना न कर्मणा मन आरम्भान् नैष्कर्म्यं पुरुषोऽश्नुते न तु सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत् कार्यतेह्यव सहकर्म स कर्म सर्व प्रकृतिर्गुण कर्मेन्द्रियाणि संयम्य यास्ति मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यास्तिन्द्रियाणि मनसा नियम्यारभतेर्जुन कर्मेन्द्रिय हि कर्मयोगमसक्तः स विशिष्यते नियतं कुरु कर्मत्वं कर्म जायो ह्यकर्मणः शरीरे यात्रापिच्यते न प्रसिद्धेत कर्मणः ये ज्ञातात् कर्मणो न्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर स यज्ञः प्रजाः सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वा मेषवोत्तिष्ठका मधु देवान् भावयत अनेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परम् अवाप्स्यथ इष्टान् भोगान् हि वो देवात् दास्यन्ते यज्ञभाविताः तैर्दत्तान् प्रदायेभ्यो यो भुङ्क्तिस्तेन एव सः यज्ञशिष्टासिनः सन्तु मुच्यन्ते सर्वकिल विषये पुञ्जते ते तु पापा एव चन्ति आत्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्यसम्भवः यज्ञात् भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति यस्तात्मरतिरेवस्य दात्मतृप्तः समानवः आत्मनैव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चाशिश्रभूतेषु क्वचिदर्थव्यपाश्रयः तस्मादशक्तः सततं कार्यं कर्म समाचर अशक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव संसिद्धि मास्थिता जनकादयः लोकसङ्ग्रहम् एवापि संस्पर्शन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठस्तत् देवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तुमवाप्तव्यं वर्त एव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्मणि तन्त्रितः मम वर्तमानुवर्तन्ते मनुष्यः पार्थ सर्वशः उत्सि देयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्तास्य मुपहन्यामि नः प्रजाः सक्तः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्यात् विद्वांस तथा सक्तः शिखेश्वरलोकसङ्ग्रहं न बुद्धिभेदं जनये न ज्ञानं कर्म सङ्गिनां जोषेत् सर्वकर्माणि विद्यान्युक्तः समाचरं प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्वविद्युमहाबाहो गुणकर्मविभागयः गुणाङ्गुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णभिन्नविचालयत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा सन्न्यस्याध्यात्मचेतसा निराशीर्निममो निराशीर्निर्ममो भूत्वा युद्धस्व विगतज्वरः ये मे मतमिदं नित्य मनुतिष्ठन्ति मानवः सदावन्तो न श्रूयन्तु मुच्यन्ते इत्यभिकर्मभिः ये तद्भ्य श्रूयन्तु नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढास्तान् विद्धि नष्टा न चेतसः सदृशं चिष्टे स्वस्यः प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषोऽपि अवस्थितौ तयोर्नवसमागच्छे तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मोऽभिगुणः परधर्मान् स्वनुष्ठितः स्वधर्मे निधनं श्रेयः परधर्मोभयावः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वाष्णेय बलादिव नियोजितः श्रीभगवान् उवाच काम एष क्रोध एष रजोगुणसमुद्भव महासनो महापाप्मा विधेनमिह वैरिणं धूमेनावृते बनिर्यथा दर्शो मलेन च यथुल्भेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धि रस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्तिदेहिनं तस्मात् त्वमिन्द्रियाणि आदौ नियम्य भरत नियम्य भरतर्षभः
पापानं प्रदेहेनं ज्ञान विज्ञान नाशनम इंद्रियाणि पराण्या हो इंद्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर् यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्थितभयात्मानमात्मना जय शत्रु महाबाहो कामरूपं दुराशनम् इति श्रीमान् ओं तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णं संवादे कर्मयोगनां तृतीयोऽध्यायः श्रीहरये नमः श्रीकृष्णगोविन्द हरे मुरारे हे नाथ नारायण वासुदेव गुहेतु वस्वामितु देव गोविंद दामोदर माधवेति गोविंद गोविंद हरे मुरारे गोविंद गोविंद मुकुंद कृष्ण गोविंद गोविंद रथांगपाणि गोविंद दामोदर माधवेति ध्येयं गीता नाम सहस्रं ध्येयं श्रीपतिरूपमजस्रं नेयं सज्जनसङ्गे चित्तं देयं दीनजनाय च वित्तं भज गोविन्दं गोविन्दं भज मूढमते अथ चतुश्लोकी भागवतं ज्ञानं परमगुह्यं मे यद्विज्ञानसमन्वितं सरहस्यं तदङ्गं च गृहाण गदितं मया यावानहं यथा भावो यद्रूप गुणकर्मक तथैव तत्विज्ञानमस्तु ते मदनुग्रहात् अहमेवासमेवाग्रे नान्यद्य सदसत्परं पश्चात् अहं यदेत च यो वशिष्येत सोऽस्म्यहं ऋतेऽर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायं यथा भासो यथा तमः यथा महन्ति भूतानि भूतेषु चावचेषु नु प्रविष्टानि प्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञासीं तत् जिज्ञासुनात्मन अन्वयवेद्रेकाव्यं यत् स्यात् सर्वत्र सर्वदा एतन्मतं समातिष्ठ परमेण समाधिना भवान् कल्पविकल्पेषु न विमोह्यति करहि चिद् ॐ शान्तिः शान्ति शान्ति ब्रह्मणे नमः यो ब्रह्माणं विधाति पूर्वं यो वै वेदांश प्रणोति तस्मै तग्मदेव मातृबुद्धिप्रकाशं मुमोक्षुर्वै शरणमहं प्रपद्ये